ओङ्कारपञ्जरशुखीं उपनिषदुद्यानकेलिकलकण्ठीम् आगमविपिनमयूरीम् आर्यामन्तर्विभावये गौरीं दयामानदीर्घनयनां देशिकरूपेण दर्शिताभ्युदयां वामकुचनिहितवीणां वरदां सङ्गीतमातृकां वन्दे श्यामतनुसौकुमार्यं सौन्दर्यानन्दसम्पदुन्मेषां तरुणिमकरुणापुरां मदजलकल्लोललोचनां वन्दे नखमुखमुखरितवीणानादरसास्वादनवनभोल्लास मुखमम्बमोदयतु मां मुक्ताताटङ्कमुग्धहसितं ते सरिगमपधनिरतां तां वीणासङ्क्रान्तकान्तहस्तां तां शान्तां मृदुलस्वान्तां कुचभरतां तां नमामि शिवकान्ताम् अवटुतटघटितचूलिताडितताळीपलाशताटङ्का वीणावादनवेलाकम्पितशिरसं नमामि मातङ्गीं वीणारवाणुशङ्गं विकचमुखाम्बोजमाधुरीभृङ्गं करुणापूरतरङ्गं कलये मातङ्गकन्यकापाङ्गम् मणिभङ्गमेचकाङ्गीं मातङ्गीं नौमि सिद्धमातङ्गीं यौवनवनसारङ्गीं सङ्गीताम्भोरुहानुभवभृङ्गीं मेचकमासेचनकं विद्यादृष्टान्तमध्यभागं ते मातस्तव स्वरूपं मङ्गलसङ्गीतसौरभं मन्ये नवरत्नमाल्यमेतद्रचितं मातङ्गकन्यकाभरणं यः पठेति भक्तियुक्तः स भवेद्वागीश्वरः साक्षात् इति काళిదాసకృతశ్రీశ్యామలా నవరత్నమాలికా స్తోత్రం। ఈ వీడియో మీకు నచ్చినా ఉపయోగపడినా ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్।